अथ सप्तम सर्ग तस्यामात्या गुणैरासीन् निक्ष्वाकुः सुमहात्मनः मन्त्रज्ञाश्चेङ्गिताज्ञाश्च नित्यं प्रियहिते रतः अष्टो बभूव वीर्यस्य तस्यामात्या यशोश्विनः सूचयश्चानुरक्ताश्च राजकृतेषु नित्यशः धृष्टिर्जयन्तो विजयः सुराष्ट्रो राष्ट्रवर्धनः आकोपो धर्मपालश्च सुमन्त्रश्चाष्टमूर्धविद् ऋत्विज्ञो द्वाभितौ मतौ तस्यास्तामृषि सत्तमौ वसिष्ठो वामदेवश्च मन्त्रिणाश्च तथा परे सुयज्ञोऽप्यथ जावालिः कश्यपोऽप्यथ गौतमः मार्कण्डेयस्तु दीर्घायुस्तथा कात्यायनो द्विजः एतैर्ब्रह्मर्षिभिर्नित्य मृत्युजस्तस्य पौर्वकः विद्या विनीता श्रीमन्तः कुशला नियतेन्द्रियः श्रीमन्तश्च महात्मानः शास्त्रज्ञा दृढविक्रमः कीर्तिमन्तः प्रणिहीता यथा वचनकारिणः तेजः क्षमा यशः प्राप्तः स्मितपूर्वाभिभाषिणः क्रोधात् कामार्थहेतोर्वा न ब्रूय रुणनितं वचः तेषामविदितं किञ्चित् स्वेषु नास्ति परेषु वा क्रियमाणं कृतं वापि चारेणापि चिकीर्सितं कुशलाव्यवहारेषु सौहृदेषु परीक्षितः प्राप्तकालं यथा दण्डं धारयेयुः सुतेष्वपि कोशसङ्ग्रहणे युक्ता बलस्य च परिग्रहे अहितं चापि पुरुषं न हिंस्यो रविदूषकं वीराश्च नियतोत्स्याः राजशास्त्रमनुष्ठितः शुचीनां रक्षितारश्च नित्यं विषयवासिनां ब्रह्मच्छत्रमहिंसन्तस्ते कोशं सम्पूरयन् सुतीक्ष्णदण्डः सम्प्रेक्ष्य पुरुषस्य वलावलं शुचीनामेकबुद्धीनां सर्वेषां सम्प्रजानतां नासीत् पुरे वा राष्ट्रे वा मृषावादीनरः कचित् क्वचिन्न दृष्टस्त्रासीत् परदाररतिर्नरः प्रशान्तं सर्वमेवासीत् राष्ट्रं पुरवरं च तत् सुवाससः सुवेशाश्च ते च सर्वे शुचिव्रतः हितार्थाश्च नरेन्द्रस्य जाग्रतो नयचक्षुषा गुरोर्गुणगृहीताश्च प्रख्याताश्च पराक्रमे हि विदेशेष्वपि विज्ञातः सर्वतो बुद्धिनिश्चयः अभितो गुणवन्तश्च न चासन् गुणवर्जितः सन्धिविग्रहतत्त्वज्ञः प्रकृत्या सम्प्रदान्विता मन्त्रसंवरणे सक्तः सक्तः सूक्ष्मासु बुद्धिषु नीतिशास्त्रविशेषज्ञः सततं प्रियवादिनः ईदृशैस्तैरमात्रैश्च राजा दशरथो नगः उपपन्नो गुणोपेतैर्रन्वसा सद्वसुन्धराम् अव्यक्ष्यमाणश्चारेण प्रजाधर्मेण रक्षयन् प्रजानां पालनं कुर्वन् धर्मं परिवर्जयन् विश्रुतस्त्रेषु लोकेषु वदान्यः सत्यसङ्गरः विश्रुतस्त्रेषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रः शशास पृथिवीमिमां नाध्यगच्छादिशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रावान्नतसामन्तः प्रतापहतकण्टकः स शशास जगद्राजा दिवि देवपतिर्यथा तै मन्त्रिभिर्मन्त्रहितैर्निविष्टैर्भृतोऽनुरुक्तेः कुशलैः समर्थैः स पार्थिवो दीप्तमवापयुक्तस्तेजोमयो गोभिरिबोधितोऽर्कः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तमः सर्गः।